श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तम् तमर्जुनं मल्लिकपूर्वमेनं नमामि संसारसमुद्रसेतुम् अवन्तिकाया विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योपरिरक्षणार्थम् वन्दे महाकालमहासुरेशम् कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धा त्रिपुरे वसन्तम् ओङ्कारमीशं शिवमेकमीरे पूर्वोत्तरीप्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतम् सुरासुराराधितपादपद्मम् श्रीवैद्यनाथं तमहं नमामि यण्डाकिनिशाकिनिकासमाजे निषेव्यमाणं पिशिताशनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसंख्यै श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि या मे सदङ्गे नगरे तिरम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये सन्नन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकं पाशुनाशं प्रयाति तन्त्र्यम्बकमीशमीदे महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रे सुरासुरैर्यक्षमहोरगाढ्यै केदारमीशं शिवमेकमीडे इलापुरे रम्यविशालके अस्मिन् समुल्लसन्तं च जगद्वरेण्यम् वन्दे महोदारतरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मय